ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भृगुर्वै वारुणिः वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मादेतत्प्रोवाच। अन्नम् प्राणम् चक्षुश्रोत्रम् मनो वाचमिति तगंहोवाच। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति। सतपोदप्यत सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात्। अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तगंहोवाच। तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्यत सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात्। प्राणार्थेव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणम् प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तगंहोवाच। तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्यत सतपस्तप्त्वा मनो ब्रह्मेति व्यजानात्। मनसा ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तगंहोवाच। तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्यत सतपस्तप्त्वा विज्ञानम् ब्रह्मेति व्यजानात्। विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानम् प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तगंहोवाच। तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्यत सतपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात्। आनन्दाद्धेव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दम् प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतितिष्ठति। अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। अन्नं न निन्द्यात् तद्व्रतम् प्राणो वान्नम् शरीरमन्नादम् प्राणे शरीरम् प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ने प्रतिष्ठितम् स य एतदन्नमन्ने प्रतिष्ठितम् वेद प्रतितिष्ठति। अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। अन्नं न परिचक्षीत तद्व्रतम् आपो वा अन्नम् ज्योतिरन्नादम् अप्सज्योतिः प्रतिष्ठितम् ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ने प्रतिष्ठितम् स य एतदन्नमन्ने प्रतिष्ठितम् वेद प्रतितिष्ठति। अन्नवानन्नादो भवति। महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। अन्नम् बहु कुर्वीत तद्रतम् पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता। तदेतदन्नमन्ने प्रतिष्ठितम् स य एतदन्नमन्ने प्रतिष्ठितम् वेद प्रतितिष्ठति। अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या। न कञ्चन वसतो प्रत्याचक्षीत तद्रतम् तस्माद्ययाजयाज विधया बह्वन्नम् प्राप्नुयात्। अराध्यस्मान्नमित्याचक्षते एतद्वै मुखतोऽन्नगम् राद्धम् मुखतोऽस्मान्नगम् राध्यते। एतद्वै मध्यतोऽन्नगम् राद्धम् मध्यतोऽस्मान्नगम् राध्यते। एतद्वा अन्ततोऽन्नगम् राद्धम् अन्ततोऽस्मान्नगम् राध्यते। य एवम् वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषी समाज्ञाः। अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति। तन्मह इत्युपासीत महान् भवति। तन्मन इत्युपासीत मानवान् भवति। तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति। तद्ब्रह्मणः परिमल इत्युपासीत पर्येणम् म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रियाभ्रातृव्याः। स यश्चायम् पुरुषे यश्चासावादित्ये स एकः स य एवम् विद्। अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतम् प्राणमयमात्मानमुपसङ्क्रम्य एतम् मनोमयमात्मानमुपसङ्क्रम्य एतम् विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्नेकामरोऽप्यनुसञ्चरन् एतत्सामगायन्नास्ते। हा वो हा वो हा वो अहमन्नमहमन्नमहमन्नम् अहमन्नादोऽहमन्नादोऽहमन्नादः अहग्निश्लोककृदहग्निश्लोककृदहग्निश्लोककृत् अहमस्मि प्रथमजारतास्य पूर्वम् देवेभ्यो अमृतस्य नाभाय यो मा ददाति स हि देव मा वाः। अहमन्नमन्नमदन्तमाद्मि अहम् विश्वम् भुवनमभ्यभवाम् सुवर्णज्योतिः य एवम् वेद इत्युपनिषत्। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।